आदित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्तर्याये सर्वं जगदन्तर्तिष्ठति सर्वं जगदन्तर्जगदीश्वरि सर्वं जगदन्तर्जगदेहि त्वं भूयापो नलो निलो नभः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः वायुयोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्सुः गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरघृतं तारेणघृतम् एतत्तमनुस्वरूपं गणारं पूर्वरूपं अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नागस्वन्धानं संहितासन्धिः एषा गणेशविद्या गणपतिः गायत्री चन्द्रः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं भासमङ्कुशधारिणं प्रदण्डवरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तमिलम्बोदरं शूर्पकर्णं रक्तवाससं रक्तगङ्गाललिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादो पृथ्वे पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः यो देवेभ्यः श्रीयुगं पुरा मन्दामिभ्रूणादहं शतं धामानि सप्तच शतं वो अम्बधामानि सहस्रमो भोः तथा चक्रत्वो यूयमिमं मे अगधं कृता पुष्पावते प्रसोमने फलनेरफला उता अश्वाहिव सजित्वरेर्धत्पारजिष्णवः मोषधेरिति मातरस्तत्त्वो देवीर्वक्रुवे नभाकुंसि विघ्नतीरितरपश्चातजमानाः अश्वत्थेवो निषदनं वर्णेवो वसविकृता ओभाजैत्यादशयत्सनपथपूरुषं यजहं वाजयन्निवा ओषधीरुहस्तादधे आत्मायमस्यति पुरादीवगृहो यथा